श्रीराजराजेश्वरी सुप्रभातम्। नानाविधाः पक्षिविशेषसङ्घाः आहारसम्पादनसक्तचित्ताः आबद्धमाला गगने चरन्ति श्रीराजराजेश्वरी सुप्रभातम्। स्वच्छाम्बुसम्पूरजलाशयेषु पक्षप्रभाभासुरहंसपङ्क्तिः करोति शावैः कलरावमध्या श्रीराजराजेश्वरी सुप्रभातम्। उत्तालसीमोन्नतपर्वताग्रात् वेगात् पतद्वारि महाप्रवाहाः त्वत्पादसंक्षालनपञ्चधाराः श्रीराजराजेश्वरी सुप्रभातम्। उत्तुङ्गगोत्रोद्भववारिपाताः सञ्जातवायुप्रकराः प्रकामम् वासन्तगन्धान् कलयन्ति तेज्या श्रीराजराजेश्वरी सुप्रभातम्। विप्रगृहाभ्यन्तरवर्तमानवेदक्रमाध्यापनमाकलय्या यथा तथम् कूजति तत्सु कालिः श्रीराजराजेश्वरी सुप्रभातम्। विप्राः सशिष्या जलपातमेत्या स्नानाद्यनुष्ठानविधिम् विधाय आयान्ति ते दर्शनकाङ्क्षयाद्या श्रीराजराजेश्वरी सुप्रभातम्।